तपनशशि तपनशिवैश्वानरमयीं निषन्नां षन्नामा व्युपरिकमलानां तव कलां महापद्माटव्यां मृदितमलमायिन मनसा महन्तः पश्यन्तो ददति परमा भवानि त्वं धासे महि स सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तन्मयि दिशसि निजसायुज्यपदवीं मुकुन्द ब्रह्मेन्द्रा स्फुटमकुटनीराजितपदां त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्थं शम्भोः अपरमपि शङ्के ऋतमभूत् यदेतत्वद्ध्रूपं सकलमरुनाभं त्रिनयनं कुटिलशशि चूडालमकुटं। जगत्सूते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वेतत् स्वमपि वपुरी शस्तिरयति सदा पूर्वः सर्वं तदितमनुगृह्णाति च शिवः तवाज्ञामालम्ब्या क्षणचलितयोर्बुलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव योर्या विरचिता तथा हि त्वत्पादो द्वहनमणि पीठस्य निकटे स्थिता हि ते शश्वत् मुकुलितकरोत्तं समकुटाः विरिञ्चिः स्पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनधो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मिलतदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्राविरचना गतिप्रादीक्षिण्या क्रमणमशनात्या हुतिविधिः प्रणामः सम्पेषः सुगमखिलमात्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसितं सुधामप्यास्वार्थ्या प्रतिपयजरा मृत्युहरिणीं विपद्यन्ते विश्वे वितिशतमखाद्यादिविशदः करालं यत्क्ष्वेलं कबलितवतः कालकलना सशम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं हरिहरपुरः कैटभिदः कटोरे कोटीरे लसि जहि झम्बारिमकुटं प्रणम्रेष्वे तेषु प्रसभमुपया तस्य भवनं भवस्याभ्युत्यासे तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः घृणि फिरनि माथ्याभिरभितो निषेप्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृत्तिं तृणयतो महासंवत्ताग्निः विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः संधाय भुवनं स्थितस्तत्तत्सिद्धि तन्त्रै पशुपतिः पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रम् क्षितितलमवातीतरथितं शिवः शक्तिः कामः क्षितिरतरविशीतकिरणः स्मरोहंस शक्रः तदनुचु परा मारहरयः अमीषुल्लेखाभिः तिसृभिरस्व सानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवतां स्मरं योनिं लक्ष्मीं त्रितयमिद माधौ तव मनोः नितायैके नित्ये निरवतिमहाभोगरसिकाः भजन्ति त्वां चिन्तामणि गुणनिबद्धा शक्तिवलया शिवाग्नौ जुह्वन्तः सुरपि कृतधाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरपक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषः त्ययमुभय साधारणतया स्थितः सम्बन्धो समरसवरा समरसवरानन्दपरयोः मनस्त्वं व्योमत् मरुदसि मरुत्पारतिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायां स हि परं त्वमेवास्वात्मानां परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेनभिपृशे वाज्ञा तपनशशि तपनशि कोटिद्युतिदरं परं शम्भुं वन्दे परिमिलित पार्श्वं परचिता यमाराध्यं भक्त्या रविशशुषु चीनामविषये निरालोके लोके, लोके। निवसति भालोकभुवस्ने विशुद्धौ ते शुद्धा, शुद्धा स्फटिकविशदं व्योमजनकं शिवं सेवे देवीम् अपि शिवसमानव्यवसितां ययोः या कान्त्या यां त्याः हे विधूतान् त्वन्ता विलसति कोरीव जगति समुन्मीलस्वं वित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचराम् यदालाप अष्टा दशगुणित परिणतिः यदा तत् ते दोषात् गुणमखिलमभ्यः पय इव तव स्वादिष्टानि उत निरतं तमिडे संवर्तम् जननी महतीं ताञ्च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयार्ताया दृष्टिः शिशिरमुपचारं रचयति तटित्वं शक्त्या तिमिरपरिपङ्क्तिस्फुरनया नारत्ना, अभ आपरनपरिणतेन्द्रधनुषं तव श्यामं मेघं कमपि मणि पूरैकशरणं निषेपे वर्षन्तं हरमिहिरतस्तं त्रिभुवनम्